गिरिसाक्षा वदामसि यथा नः सर्वमिद्यक्ष्मागुं यक्ष्मागुं सुमना असत् अद्य वोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहिंस सर्वान् जम्भयन् सर्वांश जातु धान्य पराचिः सुमहरिः श्रीष्यते लक्ष्मीश पत्न्या बहुरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्याप्तम् इकडन्निखाणमुमयि खाण सर्वलोकमयि खाण द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथ्वी शान्तिराप शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधिः हरि ओम नमस्ते रुद्रमन्यव उतोत ईखवे नमः बाहुभ्यामुत तेन